राजराजेश्वर्यै नमः। एकादशोऽध्यायः। ध्यानं बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेषु। ॐ ऋषिरुवाच दिव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावह्नि पुरोगमास्तां कात्यायनीं तुष्टिवुरिष्टलाभात् विकाशी वक्त्राब्ज विकाशिताशाः। देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। आधारभूता जगतस्त्वमेका मयि स्वरूपेण यत स्थितासि। अपां स्वरूपस्थितया तवैय दाप्यायते कृष्णमलङ्गवीर्ये। तं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया। सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। विद्या समस्तास्तव देवी भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैत का ते स्तुतिः सव्यपरा परोक्तिः। सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तु परमोक्तयः। सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तुते। कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तुते। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातिनि गुणाश्रये गुणमये नारायणि नमोऽस्तुते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भक्षरिके देवी नारायणि नमोऽस्तुते। त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते। मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते। शङ्खचक्रगदाशाङ्गगृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते। गृहीतोग्रमहाचक्रे दंष्टोद्धृतवसुन्धरे वराहरूपिणी शिवे नारायणि नमोऽस्तुते। नृसिंहरूपिणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते। किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्तप्राणहरे चैन्द्रे नारायणि नमोऽस्तुते। शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते। दंष्टाकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते। लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तुते। मेधे सरस्वतीवरे भूतिबाभ्रवितामसे नियते तुम्रसी देशे नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते। एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते। ज्वालाकरालमत्युग्रं अशेषासुरसूदनं त्रिशूलं पातु नो भीतिर्भद्रकाली नमोऽस्तुते। हिनस्ति दैत्यतेजांसि स्वनेना पूर्यया जगत् सा घण्टा पातु न देवी पापेभ्यो नः सुतानिव। असुरा शृङ्गवसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके द्वाम्नता वयम्। रोगानशेषान् पहंसि तुष्टारुष्टादु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितायाश्रयतां
प्रयान्ते एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषा देवी महासुराणां रूपैरनेकै बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्यां विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु चकाद्वदन्यां मम त्वगर्तेति महान्धकारे बिभ्रामयत्येतदतीव विश्वं तदतीव विश्वं रक्षांसि यत्रोग्रविशास्य नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिभासि विश्वं विश्वेश्वरे त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेशवन्द्या भवति भवन्ते विश्वाश्रया ते त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नोरिभीतेर्नित्यं यथासुरवदादधुनैव सद्यः पापानि सर्वजगतां विषमं नयाशो उत्पाकपावकजनितांश महोपसर्गान् प्रणतानप्रसीदत्वं देवी विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव दिव्यवाच वरदाहं सुरगणावरं यन्मनसेच्छथा तं वृणोद्भवयच्छामि जगता उपकारकं देवा ऊचुः सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं दिव्यवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भचैवान्या उत्पद्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिने पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि विप्रचित्तां सुदानवां भक्तयन्त्यांश्च वैप्रचित्रान् महासुरां रक्तादन्ता भविष्यन्ति दाडिमीकुसुमोपमाः ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः रक्तादन्ता तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्या मनावृष्ट्या मनम्भसे मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययोनिजां ततश्शतेन नेत्राणां निरीक्षिष्यन्ति यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराशाकैरावृष्टे प्राणधारकैः शाकम्भरीति विख्यातं यदा यास्याम्यहं भुवे तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवेति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवेति विख्यातं तन्मे नाम भविष्यति यदारुणाक्षित्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा शङ्खेय षट्पदं त्रैलोक्यसहितार्थाय वदिष्यामि महासुरं भ्रामरीते च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरिसंशयम् ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मनमन्दरे देवी महात्मने एकादश श्री जगदम्बार्पणमस्तु। जगज्जननी जगदम्बा मात की जय। अथ द्वादशोऽध्यायः। ध्यानम्। ॐ विद्युद्दाम समप्रभां मृगपते स्कन्धस्थितां भीषणां कन्याभिकरवालखेटविलसा दत्ताभिरासेवितां हस्तैश्चक्रगदाशिखेटविशिखां चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ दिव्युवाच एभिस्तवेश्य मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्यसंशयं मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति एतद्वद्वधं शुम्भनुशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकदेशदा
शोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृत्था न चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न भयं तस्युतो वा न राजतः न शस्त्रानलतो योद्यात् कदाचित् सम्भविष्यति तस्मान्मैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं सत्ययनं हि तत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम यत्रैतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रजाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतच्चरितम् उच्चार्यं श्राव्यमेव च जानता वापि बलिपूजां यथा कृतां प्रतिच्छिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिके तस्यां ममैतन्माहात्म्यं श्रुत्या भक्तिसमन्वितः सर्वाबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं न युद्धेषु जायते निर्भयः पुमान् रिपवः संशयं यान्ति कल्याणं चोपपदीयते नन्दते न कुलां पुंसां माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम उपसर्गाः शमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नभिर्दृष्टं सुस्वप्नम् उपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रे करणमुत्तमं दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेव नाशनं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सुकृत्सु चरितं श्रुतं हरति पापानि तथारोग्यं प्रयक्षति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिः स्तुतयो याश्च ब्रह्मर्षिविकृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीते वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो बद्धो बन्धगतोऽपि वा आघूर्णितो ववातेन स्थितपोते महार्णवे पतस्तु चापि शस्त्रेषु सङ्ग्रामे भृशदारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन्मैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागवतः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधे जगद्विध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे निशुम्भ च महावीर्ये शेषा पातालमाययुः भगवती देवी सा द्वितीयापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता स विज्ञानं दृष्ट्वा रिद्धिं प्रयच्छते व्याप्तं तये तत्सकलं ब्रह्माण्डं मनुजेश्वरा महाकाल्यां महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातने भवकाले नृणां सैव लक्ष्मीर्वृद्धिपदाग्रहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते
सुता सम्भूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश मतिं धर्मे गतिं शुभां। जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी महात्म्ये द्वादशः। श्रीजगदम्बार्पणमस्तु। अथ त्रयोदशोऽध्यायः। ध्यानम्। ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतिर्धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी जयेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यस्य तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमिष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वां सुहृतः स नराधिपः प्रणिपत्य महाभाग तं ऋषिं संसृतव्रतं निर्विण्णोति ममत्वेन राज्ञा प्रहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थपम्बायां नदीपुलिनसंस्थितः स च वैश्यस्तपस्तेऽपि देवी सूक्तं परं जपम् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगात्रा सुभिक्षितौ एवं समाराधयो यतो स्त्रिभिर्वर्षयतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिकाम्। ॐ देव्युवाच यत्प्रार्थते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो पप्रेरिवो राज्यमविशन् जन्मनि अत्रैव जनितं राज्यं हतशत्रुं बलं बलात् सोऽपि वैहि ततो ज्ञानं बभेन प्रणमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकम्। दिव्युवाच स्वल्पैरहोभिर्नृपते सुम्राज्यं प्राप्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतस्य भूय सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यां विष्टुता एवं देव्या वरं लब्ध्वा श्रुतः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः एवं देव्या वरं लब्ध्वा श्रुतः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः। क्लीं ॐ जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी महात्म्ये त्रयोदशः। श्रीजगदम्बार्पणमस्तु। जयकारा शेरा वाली दा बोल साचे दरबार की जय।